ಮಂಗಳವಾರದ ಈ ದಿನ ಶಕ್ತಿಶಾಲಿ ದುರ್ಗಾ ಮಾತೆಯ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸಹಸ್ರ ಪಟ್ಟು ಹೆಚ್ಚು ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ವಿದ್ಯಾಭಿವರ್ಧನೆಯಾಗುತ್ತದೆ ಶುಭ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಈ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗಲು ಮಂತ್ರವನ್ನು ಕೇಳಬಹುದು ಅಥವಾ ಪಡಿಸಬಹುದು ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿನಿತ್ಯ ಪದ್ಯ ಕೇಳುವುದರಿಂದ ಧನಾಕರ್ಷಣೆಯಾಗುತ್ತದೆ ಈ ಮಂತ್ರದ ಫಲಗಳು ಹೀಗಿವೆ ಕೆಲಸದಲ್ಲಿ ಗೆಲುವು ಸಂಕಷ್ಟ ನಾಶ ಹಾಗೂ ದುಃಖ ನಾಶ ಧನಾಕರ್ಷಣೆಯಾಗುತ್ತದೆ ಹಾಗಿದ್ದಲ್ಲಿ ಈ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿಯಾಗಿ ಕೇಳಿ ನಮ್ಮ ಚಾನಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ ಹಾಗೆ ಓಂ ದುರ್ಗಾಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ आदित्यवर्णं कौमारे मयूरवरवाहिनी पद्मासनगतागौरी महाकाली सुरार्चिता विद्याभिवर्धकं नित्यं परमार्थसाधकम् शुभदं शुभकार्येषु पठतां शृण्वतमापि ॐ श्री दुर्गायै नमः मयूरवरवाहिनी पद्मासनगथा गौरी महाकाली सुराचितविद्याभिवर्धकं नित्यं कार्येषु पण्डतां शृण्वतमापि ॐ श्री दुर्गायै नमः कौमारी मयूरवरवाणी पद्मासनगता गौरी महाकाले सुरक्षितविद्याविव कौमारी मयूरवरवाहिनी पद्मासनदतागौरी महाकाली सुराचिता विद्याभिवर्धकं नित्यं परमार्थसाधकम् शुभदं शुभकार्येषु पठतां श्रु आदित्यवर्णकौमारि मयूरभरवाहिनी पद्मासनगता गौरे महाकाली सुरार्चिता विद्याभिवर्धकं नित्यं परमार्थसाधकम् शुभदं शुभकार्येषु पठतां शृण्वतापि भिवर्धकं नित्यं परमाप्तसाधकम् शुभदं शुभकार्येषु पठतां शुभतमापि ॐ श्रीधृकार्ये नमः आदित्यवर्णं कौमार नित्यं परमार्थसाधकम् शुभदं शुभकार्येषु पठतां शृण्वतमापि ॐ श्री नमः आदित्यवर्णकौमा पद्मासनगता गौरी महाकाली सुराचिता विद्याभिवर्धकं नित्यं परमार्थसाधकं शुभदं शुभकार्येषु पठतां शृण्वतमापि ॐ श्रीदुर्गायै नमः आदित्यवर्णकौमारी मयूरवरमाणी पद्मासनदथा गौरी महाकाली सुरार्चिता विद्याविवर्धकं नित्यं परमार्थसाधकं शुभदं शुभकार्येषु पठता शृण्वतमापि श्रीदुर्गायै नमः कौमारे मयूरवरवाहिनी पद्मासनगता गौरी महाकाली सुराचिता विद्याभिवर्धकं नित्यं परमा शुभदं शुभकार्येषु पठतां शृण्वतामापि ॐ श्रीदुर्गायै नमः आदित्यवर्णकौमारी पद्मासनदता गौरी महाकाली सुरक्षिता विद्याविवर्धकं नित्यं परमान्तसाधकं शुभदं शुभकार्येषु पठतां शृण्वतमापि ॐ श्री नमः आदित्यवर् नित्यं परमार्थसाधकम् शुभदं शुभकार्येषु पठतां शृण्वतमापि ॐ श्री दुर्गायै नमः आदित्यवर्णाकौमारि शुभकार्येषु पठतां शृङ्गतमापि ॐ श्री नमः आदित्यवर्णकौमारी मयूरभरवाहि पद्मासनकथा गौरी महाकाली सुरक्षिता विद्याभिवर्धकं नित्यं परमात्मसाधकम् शुभदं शुभकार्येषु पठतां शृङ्गतमा शुभदं शुभकार्येषु पठतां शृङ्गतमापि ॐ श्री नमः आदित्यवर्णा कौमारी मयूरवरवाहिनी पद्मासनगता गौरी महाकाली सुरार्चित विवर्धकं नित्यं परमार्त साधकम् शुभकं शुभकार्येषु पटकं श्रुवतमपि ॐ श्री दुर्गायै नमः आदित्यव गता गौरी महाकाव्य सुरार्चिता विद्याविवर्धकं नित्यं परमार्थसाधकम् शुभदं शुभकार्येषु पठतां शृङ्गतमापि ॐ श्री र्णा कौमारी मयूरवरमाही पद्मासनदता गौरी महाकाली सुराचिता विद्याभिवर्धकं दिव्यं परमार्थसाधकम् शुभदं शुभकार्येषु पठतां शृङ्गतमापि ॐ श्री दुर्गायै नमः आदित्यवर्णा कौमारि मयूरवरवाहिनी पद्मासनगता गौरी महाकाली सुराक्षिता विद्याभिवर्धकं नित्यं परमार्थसाधकम् शुभदं शुभकार्येषु पठतां शृङ्गतमापि ॐ श्री दुर्गायै नमः आदित्यवर्णा कौमारी मयूरवरवाहिनी पद्मासनगता गौरी महाकाली सुराचिता नित्यं परमार्थसाधकं शुभदं शुभकार्येषु पठतां शृण्वतामापि ॐ श्रीदुर्गायै नमः आदित्यवर्णा कौमारी मयोरव पद्मासनगता गौरी महाकाली सुरार्चिता विद्याभिवर्धकं नित्यं परमार्थसाधकं शुभदं शुभकार्येषु पठतां शुभतमापि ॐ श्री दुर्गायै नमः आदित्यवर्ण ता गौरी महाकावी सुराचिता विद्याभिवर्धकं नित्यं परमात्मसाधकं शुभदं शुभकार्येषु पठतां शृण्वतापि ॐ श्री दुर्गायै नमः कौमारी पद्मासनगता गौरी महाकाली सुरार्चिता विद्याभिवर्धकं नित्यं परमार्थसाधकं शुभदं शुभकार्येषु पठतां शृण्वतामापि ॐ श्री नमः आदि कौमारी मयूरवरवाहिनी पद्मासनगता गौरी महाकाली सुराचिता विद्याभिवर्धकं नित्यं परमार्गसाधकम् शुभदां शुभकार्येषु पठतां शुभतमापि